భగవద్గీత ఇంట్రడక్షన్. భగవద్గీత హిందూ ధర్మంలోని అత్యంత పవిత్రమైన గ్రంథాలలో ఒకటి. ఇది మహాభారతంలోని భీష్మపర్వంలో భాగంగా ఉంది. శ్రీకృష్ణుడు మరియు అర్జునుడి మధ్య జరిగిన సంభాషణలో భాగంగా ఇది మనిషి జీవితానికి మార్గదర్శకంగా మారుతుంది. గీతలో శ్రీకృష్ణుడు కర్తవ్యాన్ని మాత్రమే చెయ్యి, ఫలితాలపై ఆశ పెట్టుకోకు అని బోధించాడు. మనిషి ఎలా బ్రతకాలో, ఎలా జీవించాలో, ఎలా ప్రవర్తించాలో గీత బోధిస్తుంది. భగవద్గీత చదవడం వల్ల మన మనసు ఎంతో ప్రశాంతంగా ఉంటుంది. సత్యం, ప్రేమ, కర్తవ్యం వంటి విలువలను నేర్పిస్తుంది. Bhagavad Gita English introduction. The Bhagavad Gita holds book from the Mahabharata. It is a conversation between Lord Krishna and Arjuna. It teaches us to do our duty sincere, be brave and kind, honest. Bhagavad Gita chooses us to do truth and goodness. Even today people inspire people's good and peaceful life and follow and our duties sincere, be brave. All of you chant Bhagavad Gita daily. Thank you. Om Shri Paramatmane Namaha. Atha Panchadashodhyayah. Purushottama Yogaha. Shri Bhagavan Vacha. Ujjamulamadasyakam Ashvardham Prahuravvyayam Chandamsi yasya parnami yasam veda savedavitu Adashodham prasushashashaka guna pravruddha vishaya pravala Adashamulanyana santatani कर्मानुबन्धेन मनुष्यलोके न रूपमस्ये न ततोपलभ्यते नान्तो न चारे न च सम्प्रतिष्ठा अश्वत्थमेलं सुमिरोढमूलम् असङ्गशस्येन दृढेन चित्वा तदपदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृद्धे प्रसुता पुराणे निर्माणमोहादिगसङ्गदोष आध्यात्मनित्या विनिरुद्धकामां द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै गच्छन्ति मूढा पदमव्ययन्ततो न तद्भासयते सूर्यो न शशाङ्को न पावकः एकद्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनश्शेषाणीन्द्रियाणि प्रकृतिशानि कष्यते शरीरं यदवाप्नोति यच्चावृत्कामहेश्वरः गृहीतैतानि संयाते वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं गानमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ते पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चेयं पश्यन्तात्मन्यवस्थिता यदन्तो प्रकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्न्यो तत्तेजो विद्धि मामकः गामा विश्वच भूतानि धारयाम्यहमोजसा उष्मामि चौषधि सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्ता पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्फुर
विज्ञानमपोहनं च वेदस्य सर्वैरहमेधवेदो वेदान्तकृद्येन विदेव चारम् गामिनो पुरुषो लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेरुदावृतः यो लोकत्रयमाविश्य बिभर्तव्यर ईश्वरा यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमा यो मामेवम सम्मूढो जानाति पुरुषोत्तमा स सर्वविद्वदतिमान् सर्वभारेण भारत इति गूढतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्धा बुद्धिमान् स कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्ण कृष्ण